स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यंगौः कृष्णक्रमीद सदन्मातरं पुरः पितरं च प्रयं स्वाहा स्वाहा यदक्षरपदप्रष्टं पात्रा हीनं जगद्भवे तत्सर्वं सत्यतां